यन्तु विश्यतो दब्दासो अपरीतास उद्भिदाः देवानो यथा सन्निर्विदे असन्नप्राणिभुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरिजूयतां देवानां रातिरभिनो नेततां देवानां सख्यमुपसे दिमा वयं देवान आयुः प्रतिरन्तु जीवसे तापूर्वया निविदाहु महे वयं भगं मित्रमदितिं दक्षमशिदं अर्जननं वरुणभुं सोममशिना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातो बेखजन् तन्माता पृथिवी तत्पिता द्योः तजावाणः सोमसतो मयो भुवस्तदशिना शृणुतं विष्णाजुवं नातमीशानं जगतसुखसते धियञ्जिन्ममवसे महे वयं न पूखानो यथा वेदसामसद्विदे रक्षिता वायुरदब्धाः स्वस्ति स्वस्ति न इन्द्रो विदशर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु त्रिपदशा मरुतः वृष्णिमातरः शुभं यावानो विदते कुजमयः अग्निर्जिह्वा मनवः सूर्यचक्षुषो विश्वेनो देव अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाच्छविजत्राः शिरे रङ्गे चुचुवां स्वस्तनो बिभ्रसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवादिता शुक्राजरसन्तनु नामा पुत्रासो तत्र पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्तोः अदितिर्योरदितिरन्तरिक्षमदत माता स पिता स पुत्रः विश्वे देवादितिः पञ्चजना अतदजातमदजनित्वं माद्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेति। हरि ओम।